भूतापति पशुपति नमो वाम् पतेः कामायातां मा विश्रास्तं मानो हिंसुष्टो मातपुष्पदः क्रोत्रे मासरीरादिकट्टाभ्यो वृद्धेभ्यो ये च कृष्णा विश्यवाः क्षीगास्ते पशुपते वयांसते विघते मावीनन्त कंदायते प्राणाय याश्चाते भवरोपायः नमस्ते रुद्रकर्णमस्सहस्राक्षाय मत्या पुनस्ताते नमः कृण्म उत्तरादाधरादुत अभिवर्गाद्दिवस्पर्यन्तरिक्षाय ते नमः मुखाय ते पशुपते यानि चक्षुंसिते भवा त्वचे रूपाय सन्दृशे प्रतीचीनाय ते नमः ॐ यो रुद्रो अग्नौ यो अप्स्वा अन्तर्य ओषाधीर्विरुधा विवेश य इमा विश्वा रोदासीयोः अग्निं पुराणायि नो रजतात् हिरण्या पृथिव्याः वैश्वानरां रता जातामग्निं पाविं सम्राजामति हिञ्जानानाम् आसन्नः यन्ता देवाः हावो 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 च्योऽहम् मीढोष्टामाय प्रचेदसे प्रचेदसे मीढोष्टामाय तव्यासे प्रचेदसे इति प्राचेदसे मीढोष्टामाय तव्यासे तव्यासे मीढोष्टामाय मीढोष्टामाय तव्यासे मीढोष्टामायेति मीढुस्तामाय तव्यास इति तव्यासे भोजे मशन्तामं शन्तामं भोजे मा भोजे मशन्तामं हृदे हृदे शन्तामं भोजे मा भोजे मशन्तामं हृदे शन्तामं हृदे हृदे शन्तामं शन्तामं हृदे शन्ताममिति शन्तामं हृद इति हृदे यथा नो नो यथा यथा नो अदितिरदितिर्नो यथा यथा नो अदितिः नो अदितिरदितिर्नो नो अदितिः करः करददितिर्नो नो अदितिः करात् अदितिः करः करददितिरदितिः करत् पश्वे पश्वे करददितिरदितिः करत् पश्वे करत् पश्वे पश्वे करत् करत् पश्वे ऋभ्यो ऋभ्यः पश्वे करत् करत् पश्वे ऋभ्याः पश्वे ऋभ्यो ऋभ्यः पश्वे पश्वे ऋभ्यो यथा यथा ऋभ्यः पश्वे पश्वे ऋभ्यो यथा ऋभ्यो यथा यथा ऋभ्यो ऋभ्यो यथा गवे गवे यथा ऋभ्यो ऋभ्यो यथा गवे ऋभ्य इति ऋभ्याः यथा गवे गवे यथा पदये नमः नमो नमः नमो भवस्य
भवस्य हेत्यै जगतां पतये नमः नमो रुद्राय तथाविने क्षेत्राणाम् आदताविनैत्याविने क्षेत्राणां पतये नमः नमो नमः सूताय हत्याय वनानां पतये नमः नमो रोहिताय स्थपतये वृक्षाणां पतये नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमः नमो मृगायेति मृगाय ओषधीनां पतये नमः नमो उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषाय द्विजैः घोषाय आक्रन्दयते मुक्तीनाम् क्रन्दयते मुक्तीनां पतये नमः नमो कृष्णवीकाय धावते कृष्णवीकायेति कृष्णवीकाय धावते सत्त्वनां पतये नमः